श्रीगोदाप्रपत्तिः। श्रीभूमिनायकमनोहरदेवि मान्यो श्रीविष्णुचित्ततनये श्रितकामधेनो मातः समस्तजगतां महनीयकीर्ते गोदे त्वदीयचरणौ शरणं प्रपद्ये। श्रीभूमिनायकमनोहरदेवि मान्यो श्रीविष्णुचित्ततनये श्रितकामधेनो मातः समस्तजगतां महनीयकीर्ते गोदे त्वदीयचरणौ शरणं प्रपद्ये। श्रीधन्विनव्यनगरे तुलसीवनान्तः देवी स्वयं समुदिता जनकात्मजेव भूम्यंशतो भुवनपावनि भूसमृद्धे गोदे त्वदीयचरणौ शरणं प्रपद्ये। आरभ्य शैशवमसारतमच्युताङ्घ्रि भक्त्यै निरस्तविषयान्तरभाववन्द्ये श्रीभूसमानुपमदिव्यमहानुभावे गोदे त्वदीयचरणौ शरणं प्रपद्ये। स्वीयोत्तमाङ्गधृतमाल्यसमर्पणेन गोदेति नाम वहसि स्वयमच्युताय भाग्याधिके परमपूरुषभाग्यलब्धे गोदे त्वदीयचरणौ शरणं प्रपद्ये। तत्त्वन्तवेषु धृतमाल्यवरं मुकुन्द सङ्गृह्य मूर्ध्नि प्रवहन् मुमुदे नितान्तम् तत्प्रेमवर्णकसुसुन्दरदिव्यमूर्ते गोदे त्वदीयचरणौ शरणं प्रपद्ये। श्रीनन्दगोपसुतसुन्दरदिव्यदेह भोगाभिलाषकृतपूर्वचरित्रभाषे कल्याणि लब्धयदुनन्दनभोगपूर्णे गोदे त्वदीयचरणौ शरणं प्रपद्ये। श्रीमच्छटारिमुनिशक्तपितृत्वभावे नाथादियामुनयतीश्वरपूज्यपादे शौरे पदाब्जपरभक्तिमतां शरण्यम् गोदे त्वदीयचरणौ शरणं प्रपद्ये। त्वत्सूक्तिसिद्धममलं परमान्यमग्र्यम् हय्यङ्गवीनमपि सुन्दरबाहवेऽपि दातुर्यशक्त्युपतिरेवरलं च कर्तु गोदे त्वदीयचरणौ शरणं प्रपद्ये। प्राबोध्यकी स्तुतिवशीकृतवासुदेवे पद्मापते प्रथितभाग्यकृतावतारे गोपालबालचरितेषु कृतानुरागे गोदे त्वदीयचरणौ शरणं प्रपद्ये। कारुण्यतूर्णहृदये कमलासहाये भक्तप्रिये परमपावनवाग्विहारे श्रीभट्टनाथकुलमङ्गलदीपरेखे गोदे त्वदीयचरणौ शरणं प्रपद्ये। वज्रारविन्दमकरध्वजशङ्खचक्रच्छत्रादिलाञ्छिततलौ सरसीरुहाभौ सर्वाश्रितार्तिहरणे सपदि प्रवीणौ गोदे त्वदीयचरणौ शरणं प्रपद्ये। सौशील्यकान्तिसमताश्रितवत्सलत्वम् सौहार्ददान्तमुखसद्गुणराशिपूर्णे पुण्ये पुराङ्घ्रिपुरुषोत्तमहृद्यवृत्ते गोदे त्वदीयचरणौ शरणं प्रपद्ये। सौशील्यकान्तिसमताश्रितवत्सलत्वम् सौहार्ददान्तमुखसद्गुणराशिपूर्णे पुण्ये पुराङ्घ्रिपुरुषोत्तमहृद्यवृत्ते गोदे त्वदीयचरणौ शरणं प्रपद्ये।